श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 41 सर्गः। अथ तस्मिन्निमित्तानि दृष्ट्वा लक्ष्मणपूर्वजः सुग्रीवं सम्परिष्वज्य तदा वचनमब्रवीत्। असम्मन्त्र्य मया सार्धं तदिदं साहसं कृतं एवं साहसकर्माणि न कुर्वन्ति जनेश्वराः। संशये स्थाप्य मां चेदं बलं च सविभीषणम् कष्टं कृतमिदं वीर साहसं साहसप्रिया। इदानीं मा कृथा वीर एवं विधमचिन्तितं त्वयि किञ्चित् समापन्ने किं कार्यं सीतया मम। भरतेन महाबाहो लक्ष्मणेन यवीयसा शत्रुघ्नेन च शत्रुघ्ना स्वशरीरेण वा पुनः त्वयि चानागते पूर्वम् इति मे निश्चिता मतिः। जानतश्चापि ते वीर्यं महेन्द्रवरुणोपमा हत्वाहं रावणं युद्धे सपुत्रबलवाहनम् अभिषिच्य च लङ्कायां विभीषणमथापि च भरते राज्यमावेश्य त्यक्ष्ये देहं महाबला। तमेवं वादिनं रामं सुग्रीवः प्रत्यभाषत। तव भार्यापहर्तारं दृष्ट्वा राघव रावणं मर्षयामि कथं वीर जानन् पौरुषमात्मनः। इत्येवं वादिनं वीरम् अभिनन्द्य स राघवः लक्ष्मणं लक्ष्मीसम्पन्नम् इदं वचनमब्रवीत्। परिगृह्योदकं सीतं वनानि फलवन्ति च बलौघं संविभज्येमं व्यूह्य तिष्ठेम लक्ष्मण। लोकक्षयकरं भीमं भयं पश्याम्युपस्थितं निबर्हणं प्रवीराणां रुक्षवानररक्षसाम्। वाताश्च परुषा वान्ति कम्पते च वसुन्धरा पर्वताग्राणि वेपन्ते पतन्ति धरणीरुहाः। मेघाः क्रव्यादसङ्काशाः परुषाः परुषस्वनाः क्रूराः क्रूरं प्रवर्षन्ति मिश्रं शोणितबिन्दुभिः। रक्तचन्दनसङ्काशा सन्ध्या परमदारुणा ज्वलच्च निपतत्येतत् आदित्यादग्निमण्डलम्। आदित्यम् अभिवास्यन्ति जनयन्तो महद्भयम् दीना दीनस्वरा घोराः अप्रशस्ता मृगद्विजाः। रजन्याम् अप्रकाशश्च सन्तापयति चन्द्रमाः कृष्णरक्तान्तपर्यन्तः यथा लोकस्य संक्षये।
ह्रस्वो रूक्षो प्रशस्तश्च परिवेशः सुलोहितः आदित्यमण्डले नीलं लक्ष्मण दृश्यते दृश्यन्ते न यथावच्च नक्षत्राण्यभिवर्तते युगान्तमिव लोकस्य पश्य लक्ष्मण शंसति काकाः स्येनास्तथा गृध्राः नीचैः परिपतन्ति च शिवाश्चाप्यशिवा वाचः प्रवदन्ति महास्वनाः क्षिप्रम् अद्य दुराधर्षां लङ्कां रावणपालिताम् अभियामजवेनैव सर्वतो हरिभिर्वृताः इत्येवं संवदन् वीरः लक्ष्मणं लक्ष्मणाग्रजः तस्मादवातरच्छीघ्रं पर्वताग्रान्महाबलः अवतीर्य च धर्मात्मा तस्माच्छैलात् स राघवः परैः परमदुर्धर्षं ददर्श बलमात्मनः सन्नह्यतु स सुग्रीवः कपिराजबलं महत् कालग्नो राघवः काले संयुगायाभ्यचोदयत् ततः काले महाबाहुः बलेन महतावृतः प्रस्थितः पुरतो धन्वी लङ्काम् अभिमुखः पुरीम् तं विभीषणसुग्रीवौ हनूमान् जाम्बवान् नलः वृक्षराजस्तथा नीलः लक्ष्मणश्चान्वयुस्तदा ततः पश्चात् सुमहती पृतनर्षवनौकसाम् प्रच्छाद्य महतीं भूमिम् अनुयाति स्म राघवम् शैलशृङ्गाणि शतशः प्रवृद्धांश्च महीरुहान् जगृहुः कुञ्जरप्रख्याः वानराः परवारणाः तौ त्वदीर्घेण कालेन भ्रातरौ रामलक्ष्मणौ रावणस्य पुरीं लङ्काम् आसेदतुररिन्दमौ पताकमालिनीं रम्याम् उद्यानवनशोभिताम् चित्रवप्रां सुदुष्प्रापाम् उच्चैः प्राकारतोरणाम् तां सुरैरपि दुर्धर्षाम् रामवाक्यप्रचोदिताः यथा निवेशं सम्पीड्य न्यविशन्तवनौकसः लङ्कायास्तोत्तरद्वारम् शैलशृङ्गमिवोन्नतम् रामः सहानुजो धन्वी जुगोपचरुरोध च लङ्काम् उपनिविष्टश्च रामो दशरथात्मजः लक्ष्मणानुचरो वीरः पुरीं रावणपालिताम् उत्तरद्वारमासाद्य यत्र तिष्ठति रावणः नान्यो रामाद्धितद्वारम् समर्थः परिरक्षितुम् रावणाधिष्ठितं भीमं वरुणेनेव सागरम्
सायुधैः राक्षसैर्भीमैः अभिगुप्तं समन्ततः लघूनां त्रासजननं पातालमिव दानवैः विन्यस्तानि च योधानां बहूनि विविधानि च ददर्शायुधजालानि तत्रैव कवचानि च पूर्वं तु द्वारमासाद्य नीलो हरिचमूपतिः अतिष्ठत् सह मैन्देन द्विविधेन च वीर्यवान् अंगदो दक्षिणद्वारं जग्राह सुमहाबलः वृषभेण गवाक्षेण गजेन गवयेन च हनूमान् पश्चिमद्वारं ररक्ष बलवान् कपिः प्रमाधिप्रघसाभ्यां च वीरैरन्यैश्च संगतः मध्यमे च स्वयं गुल्मे सुग्रीवः समतिष्ठत सह सर्वैर्हरिश्रेष्ठैः सुपर्णश्वशनोपमैः वानराणां तु 36 कोट्यः प्रख्यातयूथपाः निपीड्योपनिविष्टाश्च सुग्रीवो यत्र वानरः शासनेन तु रामस्य लक्ष्मणः स विभीषणः द्वारे द्वारे हरीणां तु कोटिं कोटिं न्यवेशयत् पश्चिमेन तु रामस्य सुग्रीवः सह जाम्बवान् अदूरान् मध्यमे गुल्मे तस्थौ बहुबलानुगः ते तु वानरशार्दूलाः शार्दूला इव दंष्ट्रिणः गृहीत्वा द्रुमशैलाग्रान् हृष्टा युद्धाय तस्थिरे सर्वे विकृतलाङ्गूलाः सर्वे दंष्ट्रानखायुधाः सर्वे विकृतचित्राङ्गाः सर्वे च विकृताननाः दशनागबलाः केचिद्दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवुः तुल्यविक्रमाः सन्ति चौघबलाः केचिच्छतगुणोत्तराः अप्रमेयबलाश्चान्ये तत्रासन् हरियूथपाः अद्भुतश्च विचित्रश्च तेषामासीत् समागमः तत्र वानरसैन्यानां शलभानामिवोद्यमः परिपूर्णमिवाकाशं सञ्छन्नेव च मेदिनी लङ्कामुपनिविष्टैश्च सम्पतद्भिश्च वानरैः शतं शतसहस्राणां पृथग्वृक्षवनौकसां लङ्काद्वाराण्युपाजग्मुः अन्ये योद्धुं समन्ततः आवृतः स गिरिः सर्वैः तैः समन्तात् प्लवङ्गमैः अयुतानां सहस्रं च पुरीं तामभ्यवर्तत वानरैर्बलवद्भिश्च बभूव द्रुमपाणिभिः संवृता सर्वतो लङ्का दुष्प्रवेशापि वायुना
राक्षसा विस्मयं जग्मुः सहसाभिनिपीडिताः वानरैर्मेघसङ्काशैः शक्रतुल्यपराक्रमैः महान् शब्दोऽभवत् तत्र बलौघस्याभिवर्ततः सागरस्येन भिन्नस्य यथा स्यात् सलिलस्वनः तेन शब्देन महता सप्राकारा सतोरणा लङ्का प्रचलिता सर्वा सशैलवनकानना रामलक्ष्मणगुप्ता सा सुग्रीवेण च वाहिनी बभूव दुर्धर्षतरा सर्वैरपि सुरासुरैः राघवः सन्निवेश्यैव सैन्यं स्वं रक्षसां वधे सम्मन्त्र्य मन्त्रिभिः सार्धं निश्चित्य च पुनः पुनः आनन्तर्यम् अभिप्रेप्सुः क्रमयोगार्थतत्त्ववितो विभीषणस्यानुमते राजधर्मम् अनुस्मरन् अङ्गदं वालितनयं समाहूयेदमब्रवीत् गत्वा सौम्य दशग्रीवं ब्रूहि मद्वचनात्कपे लङ्घयित्वा पुरीं लङ्कां भयं त्यक्त्वा गतौ व्यथः भ्रष्टश्रीकगतैश्वर्य मुमूर्षो नष्टचेतना ऋषीणां देवतानां च गन्धर्वाप्सरसां तथा नागानामथ यक्षाणां राज्ञां च रजनीचरा यच्च पापं कृतं मोहात् अवलिप्तेन राक्षसा तस्य पापस्य सम्प्राप्ता व्युष्टिरद्य दुरासदा नूनम् अद्य गतो दर्पः स्वयंभूवरदानजः यस्य दण्डधरस्तेऽहं दाराहरणकर्षितः दण्डं धारयमाणस्तु लङ्काद्वारे व्यवस्थितः पदवीं देवतानां च महर्षीणां च राक्षस राजर्षीणां च सर्वेषां गमिष्यसि मया हतः बलेन येन वै सीतां मायया राक्षसाधमा मामतिक्रामयित्वा त्वं हृतवांस्तन्निदर्शय अराक्षसमिमं लोकं कर्तास्मि निशितैः शरैः न चेच्छरणमभ्येषि मामुपादाय मैथिलीम् धर्मात्मा रक्षसां श्रेष्ठः सम्प्राप्तोऽयं विभीषणः लङ्कैश्वर्यं ध्रुवं श्रीमान् अयं प्राप्नोत्यकण्टकम् न हि राज्यम् अधर्मेण भोक्तुं क्षणमपि त्वया शक्यं मूर्खसहायेन पापेनाविदितात्मना युध्यस्व वा धृतिं कृत्वा शौर्यम् आलम्ब्य राक्षस मच्चरैस्त्वं रणे शान्तः ततः पूतो भविष्यसि यद्वा विशसि लोकां स्त्रीन् पक्षिभूतो मनोजवः मम चक्षुष्पथं प्राप्य
न जीवन् प्रतियास्यसि। ब्रवीमि त्वां हितं वाक्यं क्रियताम् और्ध्वदैहिकं सुदृष्टा क्रियतां लङ्का जीवितं ते मयि स्थितम्। इत्युक्तः स तु तारेयः रामेणाक्लिष्टकर्मणा जगामाकाशमाविश्य मूर्तिमानिव हव्यवाट्। सोऽतिपत्यमुहूर्तेन श्रीमान् रावणमन्दिरं ददर्शासीनमव्यग्रं रावणं सचिवैः सह। ततस्तस्या विदूरे सह निपत्य हरिपुङ्गवः दीप्ताग्निसदृशस्तस्थौ अङ्गदः कनकाङ्गदः। तद्रामवचनं सर्वम् अन्यूनाधिकमुत्तमं सामात्यं श्रावयामास निवेद्यात्मानमात्मना। दूतोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः वालिपुत्रोऽङ्गदो नाम यदि ते श्रोत्रमागतः। आहत्वां राघवो रामः कौसल्यानन्दवर्धनः निष्पत्य प्रतियुध्यस्व नृशंस पुरुषो भव। हन्तास्मि त्वां सहामात्यं सपुत्रज्ञातिबान्धवं निरुद्विग्नास्त्रयो लोकाः भविष्यन्ति हते त्वयि। देवदानवयक्षाणां गन्धर्वोरगरक्षसां शत्रुम् अद्योद्धरिष्यामि त्वां ऋषीणां च कण्टकम्। विभीषणस्य चैश्वर्यं भविष्यति हते त्वयि न चेत् सत्कृत्य वैदेहीं प्रणिपत्य प्रदास्यसि। इत्येवं परुषं वाक्यं ब्रुवाणे हरिपुङ्गवे अमर्षवशमापन्नः निशाचरगणेश्वरः। ततः स रोषतां राक्षः शशास सचिवांस्तदा। गृह्यतामेष दुर्मेधाः वध्यतामिति चासकृत्। रावणस्य वचः श्रुत्वा दीप्ताग्निसमतेजसः जगृहुस्तं ततो घोराः चत्वारो रजनीचराः। ग्राहयामास तारेयः स्वयमात्मानमात्मवान् बलं दर्शयितुं वीरः यातु धानगणे तदा। सतां बाहुद्वये सक्तान् आदाय पतगानिव प्रासादं शैलसङ्काशम् उत्पपाताङ्गदस्तदा। तेऽन्तरिक्षाद्विनिर्धूताः तस्य वेगेन राक्षसाः भूमौ निपतिताः सर्वे राक्षसेन्द्रस्य पश्यतः। ततः प्रासादशिखरं शैलशृङ्गमिवोन्नतं ददर्श राक्षसेन्द्रस्य वालिपुत्रः प्रतापवान्। तत्पफालपदाक्रान्तं दशग्रीवस्य पश्यतः
पुरा हिमवतः शृङ्गं वज्रिणेव विदारितम् भङ्क्त्वा प्रासादशिखरं नाम विश्राव्य चात्मनः विनद्य सुमहानादम् उत्पपात विहायसम् व्यथयन् राक्षसान् सर्वान् हर्षयंश्चापि वानरान् स वानराणां मध्ये तु रामपार्श्वमुपागतः रावणस्तु परं चक्रे क्रोधं प्रासादधर्षणात् विनाशं चात्मनः पश्यन् निःश्वासपरमोऽभवत् रामस्तु बहुभिः हृष्टैः निनदद्भिः प्लवङ्गमैः वृतो रिपुवधाकाङ्क्षी युद्धायैवाभ्यवर्तत सुषेणस्तु महावीर्यः गिरिकूटोपमो हरिः बहुभिः संवृतस्तत्र वानरैः कामरूपिभिः चतुर्द्वाराणि सर्वाणि सुग्रीववचनात् कपिः पर्यक्रामत दुर्धर्षः नक्षत्राणीव चन्द्रमाः तेषाम् अक्षौहिणीशतं समवेक्ष्य वनौकसां लङ्काम् उपनिविष्टानां सागरं चाभिवर्तताम् राक्षसा विस्मयं जग्मुः त्रासं जग्मुः तथा परे अपरे समरोद्धर्षात् हर्षमेव प्रपेदिरे कृत्स्नं हि कपिभिः व्याप्तं प्राकारपरिखान्तरं ददृशु राक्षसा दीनाः प्राकारं वानरीकृतम् हाहाकारं प्रकुर्वन्ति राक्षसा भयमोहिताः तस्मिन् महाभीषणके प्रवृत्ते कोलाहले राक्षसराजधान्यां प्रगृह्य रक्षांसि महायुधानि युगान्तवाता इव संविचेरुः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 41 सर्गः।